इदानीं तत्र अत्सन्धिप्रकरणं समाप्तम्। अत्सन्धावेव श्रूयते खलु? हा, अत्सन्धिप्रकरणे एव प्रकृतिभावप्रकरणः अपि आयाति। इदानीं प्रकृतिभावप्रकरणम् आरब्धं वर्तते। तत्र प्रथमं सूत्रं वर्तते, तत्र डिस्टर्ब् वर्तते। आर्यन् महोदय, तत्र डिस्टर्ब् वर्तते, किं सौण्ड् आयाति? एवम्, इदानीं श्रूयते वा? नो चेत् भवान् म्यूट् करोतु, मम वाक्यं शृणोतु। एवं प्लुतप्रगृह्या अचिनित्यम् इति। प्लुतप्रगृह्या अचिनित्यम् इति त्रिपदात्मकं सूत्रं। प्लुताश्च प्रगृह्याश्च प्लुतप्रगृह्याः इति विग्रहवाक्यम्। अचि नित्यम् इति प्लुतप्रगृह्याः अचि नित्यम् इति त्रिपदात्मकं सूत्रं वर्तते। सूत्रस्य अयमर्थः वर्तते, प्लुताः प्रगृह्याश्च वक्ष्यन्ते ते अचिपरे नित्यं प्रकृत्या स्युः इति। अत्र दूराद्धूते च इत्यादिना एवं ईदूदे द्विवचनम् इति सूत्रेण च अग्रे प्लुतः एवं प्रगृह्य संज्ञाश्च विधीयन्ते, ते अत्र गृह्यन्ते इत्यर्थः। एवञ्च प्रकृत्यान्तपादम् इत्यतः प्रकृत्या इत्यनुवर्तते। तथा च प्रकृत्या अर्थात प्रकृतिभावः इत्युक्ते प्रकृत्या भवति इति प्रकृतिभावः अर्थात स्वभावेन भवति इत्यर्थः। स्वभावेन नाम यथा वर्तते तथैव तिष्ठति। इदानीम् उदाहरणार्थं देवस्थाने तत्र श्रीकृष्णस्य विग्रहः वर्तते, मूर्तिः। तत्र देवस्थाने विद्यमान कृष्णविग्रहः तथैव तिष्ठति, मूलविग्रहः। परन्तु यदि उत्सवमूर्तिः भवति चेत् तस्य उत्सवमूर्तेः तावत् बहिः अपि आगमनं वर्तते। बहिरागच्छति, देवस्थानस्य प्रदक्षिणं करोति इत्यादिकं भवति। तद्वन्नास्ति, प्रकृत्या तिष्ठति इत्युक्ते मूलरूपवत् तिष्ठति इत्यर्थः। मूलरूपवत् एवं। तथा च प्रकृत्या नाम स्वभावेन तिष्ठति इति, अर्थात् सन्धयः न भवन्ति इति यावत्। तथा च अस्य उदाहरणं दीयते इदानीं। ये हि कृष्णा अत्र गौश्चरति इत्यस्ति। ये हि कृष्णा अत्र गौश्चरति इत्यत्र दूराद्धूते च इति नकारात् अर्थात् कृष्ण इत्यत्र विद्यमान नकारात् अकारः प्लुतः भवति। दूराद्धूते च इति सूत्रेण प्लुतः भवति। तस्य अकारे अर्थात् ये हि कृष्णा अत्र इत्यत्र अकारः विद्यते, अत्र इत्यत्र। अनयोः वर्णयोः यद्यपि सवर्णदीर्घः सम्प्राप्तः, परन्तु सः सवर्णदीर्घः न भवति इत्यभिप्रायः। कुतः इत्युक्ते अत्र ये हि कृष्णा इत्यत्र तावत् दूराद्धूते च इति सूत्रेण प्लुतः आगतः,
प्लुतस्य प्लुतस्य प्रकृतिभावः भवति। अर्थात प्लुत कस्य प्लुतसंज्ञा विद्यते, अर्थात कः प्लुतत्वेन उच्चारणं क्रियते तस्य प्रकृतिभावः भवति इत्युक्तत्वात् ये हि कृष्णा अत्र गौश्चरति इत्यत्र तस्य अकारे परे न सवर्णदीर्घः इत्यभिप्रायः। एवमेव हरियेतौ इत्यस्ति। हरियेतौ इत्यत्र ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण प्रगृह्यसंज्ञं वर्तते। प्रगृह्य तत्र ईदूदेदिति रेफात् यः हरि इत्यत्र रेपात् यः इकारः वर्तते सः प्रगृह्यः। तस्य यद्यपि किं भवति, तस्य अत्र हरियेतौ इत्यवस्थायां यद्यपि तत्र यणादेशस्य प्राप्तिः वर्तते, यणादेशस्य अवकाशः विद्यते, तथा च तत्र यण् प्राप्ते सति अनेन सूत्रेण हरि इत्यत्र ईदूदे द्विवचनम् इति सूत्रेण प्रगृह्यसंज्ञं प्रगृह्यं नाम यत् द्विवचनं भवति ईकारान्तद्विवचनं तस्य प्रगृह्यसंज्ञा इति। तथा च प्रगृह्यसंज्ञायां सत्यां तत्र किं भवति, प्लुतप्रगृह्या अचि नित्यम् इति सूत्रेण तत्र प्रकृतिभावः भवति। तथा च प्रकृतिभावः भवति चेत् यथा तत्र सन्धिः न भवति इत्यर्थः। हरियेतौ इत्येव तिष्ठति इत्यभिप्रायः। एवम् अनन्तरं तत्र प्रश्नं करोति नित्यम् इति किम् इति। नित्यम् इति किम् इति। नित्यम् इति किम् अर्थात् सूत्रे तावत् नित्यग्रहणं किमर्थं कृतवन्तः इति। कुतः इत्युक्ते नित्यग्रहणं तदा एव कर्तव्यं, कदा इत्युक्ते यदि विकल्पेन भवति इति स्यात् तदा नित्यम् इति वैकल्पिकनिषेधार्थम् अत्र नित्यम् इति ग्रहणं कर्तव्यम्। अथवा यदि पूर्वसूत्रात् विभाषा अथवा वा इत्यादि पदस्य अनुवृत्तिः भवति चेत् तदापि विकल्पनिवृत्त्यर्थं तत्र नित्यम् इति नित्यग्रहणं कर्तव्यम्। परन्तु अत्र सूत्रे तावत् विकल्पतया प्रकृतिभावः इति नोक्तवन्तः। एवं पूर्वसूत्रादनुवर्तते इत्युक्ते पूर्वसूत्रादपि नानुवर्तते। भोः पूर्वसूत्रं तावत् एवं वर्तते, सर्वत्र विभाषा गोः इति। तत्र सर्वत्र विभाषा गोः इत्यत्र विभाषा इति पदं विद्यते, तत्पदम् अत्रापि अनुवर्तेत। यदि अनुवृत्तिः भवति चेत् तदा अत्रापि वैकल्पिकः प्रकृतिभावः स्यात्। तन्निवृत्त्यर्थम् अत्र नित्यग्रहणम् इति तु वक्तुं न शक्यते। कुतः इत्युक्ते सर्वत्र विभाषा गोः इत्यत्र विद्यमानविभाषा शब्दः अत्र सूत्रे प्लुतप्रगृह्या इति सूत्रे नानुवर्तते। कुतः इत्युक्ते भोः अनुवृत्तिः तावत् कस्य पदस्य भवति इति पूर्वं तावत् स्वरितेन अधिकारः इति सूत्रे उक्तवन्तः। स्वरितत्वयुक्तं शब्दस्वरूपम् अधिकृतं बोध्यम् इति। तथा च स्वरितत्वयुक्तं शब्दस्वरूपं नाम सर्वत्र विभाषा इत्यत्र विद्यमानविभाषा शब्दः स्वरितेन उच्चारणं तस्य न कृतं वर्तते। स्वरितत्वयुक्तं नास्ति तत्पदम्, अतः तस्य अनुवृत्तिः न भवति। तथा च तस्य अनुवृत्तेः अभावे अत्र वैकल्पिकप्रकृतिभावः न भवत्येव। अतः केवलं प्लुतप्रगृह्या अचि इत्येव सूत्रम् उच्यतां। किमर्थं नित्यम् इति पदं व्यर्थं खलु इति चेत् भोः
यदि नित्यम् इति नित्यपदस्य ग्रहणं न कुर्मः तर्हि किं स्यात्? हरि एतौ इत्यस्ति। हरि एतौ इत्यवस्थायां हरि इत्यत्र विद्यमान ईकारस्य अग्रे वक्ष्यमाणसूत्रेण अर्थात् इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रेण तत्र ह्रस्वसमुच्चितप्रकृतिभावः स्यात्। ह्रस्वसमुच्चितः प्रकृतिभावः भवति तत्र। कथमित्युक्ते तत्र किं वक्ति? पदान्तायिकः असवर्णे अचिपरे प्रकृत्या स्युः ह्रस्वश्च इति वदन्ति। तथा च पदान्तायिकः नाम हरि इत्यत्र विद्यमान ईकारः असवर्णे अचिपरे अर्थात् एतौ इत्यत्र एकारः ईकारस्य असवर्णः अज्वर्णः विद्यते। अतः तस्मिन् परे प्रकृत्या स्युः ह्रस्वश्च, ह्रस्वः भवति एवं प्रकृतिभावश्च भवति। तथा च ह्रस्वः यदा भवति तदा प्रकृतिभावः अपि आगत्य हरि एतौ इत्यवस्थायां हरि एतौ इति अनिष्टं रूपं संजायेत। तन्निवृत्त्यर्थं भोः कथं तेन सूत्रेण ह्रस्वसमुच्चितः भवति? कुतः इत्युक्ते प्लुतप्रगृह्या अचि इत्येव सूत्रं वर्तते चेत् तेनैव सूत्रेण नित्यं खलु भवति प्रकृतिभावः इति चेत् भोः अत्र परसूत्रं किं वर्तते इत्युक्ते इको सवर्णे इत्येव सूत्रं परसूत्रं वर्तते। तथा च प्लुतप्रगृह्या इत्यस्यापि अवकाशः वर्तते प्रकृतिभावार्थम्। एवमेव इको सवर्णे इत्यस्यापि अवकाशः वर्तते हरि एतौ इत्यवस्थायां। तथा च केन सूत्रेण भवति इत्युक्ते विप्रतिषेधे परं कार्यम्। अतः परकार्यं तावत् इको सवर्णे इति वर्तते। तेन सूत्रेण तत्र किं स्यात्? तत्र ह्रस्वसमुच्चितः प्रकृतिभावः स्यात्। तन्निवृत्त्यर्थं नित्यम् इति पदस्य ग्रहणं कृतवन्तः। नित्य इति पदस्य यद्यपि प्लुतप्रगृह्या अचि इत्येव सूत्रं क्रियते चेत् तदा एव तावदेव अलं, तथापि नित्यम् इति नित्यग्रहणस्य सामर्थ्यात् इदं सूत्रम् इको सवर्णे इति सूत्रम् अपि बाधते। तत्सूत्रमपि बाधते। तथा च तत्सूत्रं बाधित्वा अत्र हरि एतौ इत्यवस्थायां किं तत्र ह्रस्वसमुच्चितः अर्थात् इको सवर्णे इति ह्रस्वसमुच्चितः प्रकृतिभावः न भवति, अपि तु तद्वदेव अर्थात् अनेनैव सूत्रेण प्लुतप्रगृह्या अचिनित्यम् इति सूत्रेण नित्यमेव तत्र किं भवति? प्रकृतिभावः भवति इति ज्ञायते इत्यभिप्रायः। नित्यग्रहणे कृते तु तत्सामर्थ्यादेव परमपि शाकलह्रस्वम् अर्थात् शाकलह्रस्वसमुच्चित प्रकृतिभावः न भवति इति ज्ञायते। प्लुतप्रगृह्याः इति केवलप्रकृतिभाव अर्थात् अत्र केवलप्रकृतिभावः एव भवति, न तु ह्रस्वसमुच्चितः प्रकृतिभावः भवति इत्यभिप्रायः। अतः नित्यग्रहणम् आवश्यकम् इत्यभिप्रायः। अनन्तरं तत्र वर्तते एवं एकवारम् अहं तत्र वृत्तिं पठामि, सूत्रवृत्तिं पठामि। पश्यन्तु, प्लुतप्रगृह्या अचि नित्यं प्लुताः प्रगृह्याश्च वक्ष्यन्ते ते अचि परे नित्यं प्रकृत्या स्युः इति। ये हि कृष्णा अत्र गौश्चरति हरि एतौ। नित्यम् इति किं? हरि एतौ इत्यादौ अयमेव प्रकृतिभावः अर्थात् प्लुतप्रगृह्या अचि नित्यम् इत्येव प्रकृतिभावः भवति। प्रकृतिभावः यथा स्यात् इको असवर्णे इति ह्रस्वसमुच्चितः मा भूत्। ह्रस्वसमुच्चितः मा भूत् इत्युक्ते न भवेत् इत्यर्थः। ह्रस्वसमुच्चितप्रकृतिभावः न भवेत् इति। एवम् अनन्तरं सूत्रं वर्तते
इको सवर्णे शाकल्यस्य ह्रस्वश्च इति। पदान्ताः इकः असवर्णे अचि परे प्रकृत्या स्युः ह्रस्वश्च इति। अत्र सूत्रे येङपदान्तादति इति सूत्रेण पदान्तात् इति अनुवर्तते। तच्च षष्ट्यन्ततया विपरिणम्यते। तथा च पदान्तात् इति पदान्ता इकः इति लभ्यते। तथा च एवमेव अचि इत्यप्यनुवर्तते। प्लुतः प्रगृह्य अचि नित्यम् इति सूत्रेण अचि इत्यपि अनुवर्तते। तथा च एवमेव अत्र पदान्ता इकः असवर्णे अचि परे प्रकृत्या स्युः ह्रस्वश्च इति। यद्यपि तत्र प्रकृत्या इति सूत्रे नास्ति, अथापि ह्रस्वश्च इत्यत्र चकारः विद्यते खलु, स च चकारः अनुक्तसमुच्चयः। अनुक्तसमुच्चयः अर्थात् अनुक्तः यस्य उच्चारणं न कृतं वर्तते तस्यापि समुच्चयं करोति, तस्यापि ग्रहणं कर्तव्यम् इति वक्ति। तथा च चकारेण अत्र प्रकृत्यान्तपादम् इत्यतः प्रकृत्या इत्यनुवर्तते इत्यभिप्रायः। तथा च एवं सूत्रार्थः सम्पन्नः भवति। इदानीं पदान्ता इकः असवर्णे अचि परे प्रकृत्या स्युः ह्रस्वश्च वा इति। शाकल्य इति तत्र विद्यमानत्वात् शाकल्यमते भवति, महर्षिपाणिनिमते न भवति इत्यभिप्रायः। तथा च ह्रस्वश्च वा इति सूत्रार्थः सम्पद्यते। तथा च तस्य उदाहरणं भवति। इदानीं चक्री अत्र इत्यस्ति। चक्री चक्रिणौ चक्रिणः इति शब्दः। तत्र चक्री अत्र इत्यस्ति। चक्री अत्र इत्यवस्थायां चक्री इत्यत्र ईकारः वर्तते, स च ईकारः इग्वर्णः। तथा च पदान्ताः इकः असवर्णे अचि परे, अर्थात् चक्री अत्र इत्यवस्थायाम् अकारः वर्तते, अकारः असवर्णः वर्णः वर्तते। तथा च असवर्णवर्णे परे तत्र किं भवति, प्रकृतिभावः ह्रस्वश्च भवति। ह्रस्वः आगच्छति चेत् चक्रि अत्र इति भवति। प्रकृतिभावश्च भवति इत्युक्तत्वात् तत्र यण् न भवति, अपि तु चक्रि अत्र इत्येव भवति इत्यभिप्रायः। परन्तु यदा वा इत्युक्तवन्तः, यदा तु तत्र ह्रस्वसमुच्चितप्रकृतिभावः न भवति तदा किं भवति इत्युक्ते चक्री अत्र इत्यवस्थायाम् इको यणचि इति सूत्रेण यण् आगत्य तत्र चक्र्यत्र इति रूपं सिद्ध्यति इत्यभिप्रायः। अत्र ह्रस्वविधि सामर्थ्यादेव प्रकृतिभावे सिद्धे तदनुकर्षणार्थः चकारः न कर्तव्यः इति भाष्ये स्थितम् इति वक्ति। भोः पश्यतु, इदानीम् अत्र ह्रस्वश्च इत्यत्र चकारः विद्यते। चकारेण किं क्रियते इत्युक्तवन्तः, अनुकर्षणार्थः। अर्थात् अत्र प्रकृत्यान्तपादम् इति सूत्रेण प्रकृत्या इति अनुकर्षणं क्रियते इत्युक्तवन्तः। परन्तु तस्य अनुकर्षणार्थं चकारस्य ग्रहणं न कर्तव्यम् इति भाष्यकारः वक्ति। कुतः इत्युक्ते यदि चकारस्य ग्रहणं न कुर्मः चेत् तर्हि प्रकृतिभावः भवति इति न ज्ञायते खलु। अतः तस्य चकारस्य ग्रहणं कर्तव्यं खलु इति चेत् भोः तत्र चकारस्य अग्रहणे अपि प्रकृतिभावः भवत्येव। कथमित्युक्ते भोः पश्यतु, इदानीं सूत्रम् एवमेव वर्तते। इको सवर्णे शाकल्यस्य ह्रस्वः इत्यस्ति इति मन्यताम्। तदा ह्रस्वः भवति इत्युक्ते चक्री अत्र इत्यवस्थायां ह्रस्वः भवति, अर्थात् असवर्णे अचि परे ह्रस्वः। तथा च ह्रस्वः भवति चेत् तदा चक्री अत्र इति भवति। चक्री अत्र इत्यवस्थायाम् अर्थात् ह्रस्वः भवति
तदनन्तरं किं भवति इत्युक्ते चक्री अत्र इत्यत्र कस्य अवकाशः विद्यते? इको यणचि इति सूत्रस्य अवकाशः विद्यते। तथा च तेन सूत्रेण यण् भवति। यण् भवति चेत् चक्र्यत्र इति रूपं भवति। तर्हि ह्रस्वे कृते अपि तत्र चक्र्यत्र इति रूपं भवति। विकल्पः इत्युक्तत्वात् चक्री अत्र इति दीर्घे सति, दीर्घे सत्यपि तत्र किं रूपं भवति? चक्र्यत्र इति यण् आगत्य चक्र्यत्र इत्येव रूपं भवति। तथा च ह्रस्वे कृते अपि चक्र्यत्र इति रूपं भवति। ह्रस्वे अकृते अपि चक्र्यत्र इति रूपं भवति चेत् तर्हि किमर्थम् इदं सूत्रं वक्तव्यम्? इदं सूत्रं तावत् व्यर्थमेव भवति खलु। चक्री अत्र इत्यत्र तावत् ह्रस्वे कृते अपि तत्र यण् भवति चेत् चक्र्यत्र इति रूपं, ह्रस्वे अकृते अपि तद्वदेव भवति चेत् चक्र्यत्र इत्येव भवति चेत् तर्हि इदं सूत्रं व्यर्थमेव खलु। किमर्थम् इदं सूत्रम् आवश्यकम्? अतः अत्र ह्रस्वविधानसामर्थ्यात्, परन्तु सूत्रं तावत् महर्षिपाणिनिना आरब्धं वर्तते, तस्य सार्थक्यं वक्तव्यं। तथा च अनेन सूत्रेण यदि ह्रस्वः भवति चेत् तस्य किमपि प्रयोजनं वक्तव्यं। किं तत् प्रयोजनम् इत्युक्ते अस्य प्रयोजनं तावत् तत्र सन्धिः न भवति, अर्थात् प्रकृतिभावः भवति इत्येव ज्ञायते। तथा च ह्रस्वविधान सामर्थ्यादेव तत्र सन्धिः न भवति इति ज्ञायते चेत् किमर्थं तदनुकर्षणार्थः, अर्थात् सन्धिः न भवति प्रकृतिभावः भवति इति प्रकृत्यान्तपादम् इति सूत्रात् प्रकृत्या इति अनुकर्षणार्थः चकारः व्यर्थः एव इति भाष्यकारः वदति इत्यभिप्रायः। भवतु नाम इदानीम् अस्माभिः किं कर्तव्यम्? अस्माभिः सूत्रकारः चकारस्य ग्रहणं कृतवान्, भाष्यकारः वक्ति पतञ्जलिमहर्षिः तस्य ग्रहणं मा भूत्, तस्य ग्रहणस्य प्रयोजनमेव नास्ति इति चकारग्रहणं मास्तु इति भाष्यकारः वक्ति। सूत्रकारस्तु तत्र चकारस्य ग्रहणं कृतवान् वर्तते। तथा च कस्य मतस्य अनुसरणम् अस्माभिः कर्तव्यम्? इदानीम् उभावपि, अर्थात् सूत्रकारः एवं भाष्यकारश्च अस्माकम् आदरणीयौ एव, उभावपि आदरणीयव्येव भवतः। अतः कस्य मतस्य अनुसरणं कर्तव्यम् इति चेत् अस्माकं व्याकरणशास्त्रे वैयाकरणानां मते तावत् अयं नियमः वर्तते, यथोत्तरं मुनीनां प्रामाण्यम् इति। उत्तरोत्तरं मुनीनां प्रामाण्यम्, अर्थात् उत्तरोत्तरं प्रथमः कः? महर्षिपाणिनिः, अनन्तरं वार्तिककारः कात्यायनः, अनन्तरं वर्तते भाष्यकारः। तथा च उत्तरः कः भवति? उत्तरोत्तरः कः भवति? महर्षिः पतञ्जलिः भवति। अतः पूर्वः तावत् महर्षिपाणिनिः, उत्तरः तावत् महर्षि पतञ्जलिः। अतः तस्य मतस्यैव अनुसरणं कर्तव्यम् इत्यभिप्रायः। एवम् अवगतम् इति मन्ये। एवम् अनन्तरं विद्यते किञ्चित् वार्तिकं विद्यते तत्र। एवम् अनन्तरं पदान्ताः इति किम् इति। पदान्ताः इति किम्? तत्र गौर्यौ इत्यस्ति। गौरी औ इत्यवस्थायां यदि पदान्ताः इति न वदामः तर्हि सूत्रार्थः एवं स्यात्, इकः असवर्णे अचिपरे प्रकृत्या स्युः ह्रस्वश्च इति एव सूत्रं स्यात्। एवं यदि सूत्रार्थः भवति चेत् तर्हि गौरी औ इत्यवस्थायाम् अपि गौरी इत्यत्र ईकारः इग्वर्णः, असवर्णः अज्वर्णः औकारः परे वर्तते इति कृत्वा अत्रापि ह्रस्वसमुच्चितः प्रकृतिभावः स्यात्।
तन्माभूत्, परन्तु तत्र ह्रस्वसमुच्चितप्रकृतिभावः अस्माकं न इष्टः, अतः तत्र माभूत् इत्येतदर्थं पदान्ताः इति उक्तवन्तः। इदानीं सूत्रार्थः पदान्तायिकः असवर्णे अचिपरे प्रकृतिभावः एवं ह्रस्वश्च इति भवति। तथा च इदानीं तत्र गौरी औ इत्यवस्थायाम् औकाररूपसुप्रत्यये परे गौरी इत्यस्य पदसंज्ञा नास्ति। पदसंज्ञायाः अभावात् तत्र पदान्ताः इकः एव ह्रस्वसमुच्चितप्रकृतिभावः भवन्ति, परन्तु अत्र गौरी औ इत्यवस्थायां पदसंज्ञायाः अभावात्, कुतः गौर्यौ इत्यस्य पदसंज्ञा वर्तते, अर्थात् सुबन्तस्यैव पदसंज्ञा, न तु सुप्रत्यये परे पूर्वस्य पदसंज्ञा वर्तते, अतः तत्र ह्रस्वसमुच्चितः प्रकृतिभावः न भवति इत्यभिप्रायः। एवं अनन्तरं न समासे इत्यस्ति। न समासे इति, न समासे अर्थात् तत्र वाप्यश्वः इति दृष्टान्तः विद्यते। समासे अयं प्रकृतिभावः अर्थात् ह्रस्वसमुच्चितप्रकृतिभावः न भवति इत्यभिप्रायः। तत्र कथमित्युक्ते वाप्याम् अश्वः वाप्यश्वः इति भवति। वाप्याम् अश्वः वाप्यश्वः इति अर्थात् वाप्यां नाम कूपः, कूपे अश्वः विद्यते इत्यभिप्रायः। कूपाधिकरणक अश्वः इत्यस्ति। तत्र वाप्याम् अश्वः इत्यवस्थायां तत्र सप्तमी तत्पुरुषसमासः क्रियते। सप्तमी तत्पुरुषसमासे अत्र अलौकिकविग्रहवाक्यम् इत्यप्यस्ति। विग्रहवाक्यं वाप्याम् अश्वः वाप्यश्वः इति यदि विग्रहवाक्यं कुर्मः तस्य नाम विद्यते लौकिकविग्रहवाक्यम् इति। तदेव वाप्याम् अश्वः इति त्यक्त्वा वाप्याम् इत्यत्र वापी शब्दः, तत्र वाप्याम् इति कदा भवति? ङि इति प्रत्यये सति, सप्तमी विभक्ति एकवचन प्रत्यये सति वाप्याम् इति भवति। तथा च वापी ङि इत्यवस्थायां, तथा च वापी ङि अश्वः इत्यत्र अश्वास इति यदि वापी ङि अश्वास इति यदि वदामः, अस्य वाक्यस्य अलौकिकविग्रहवाक्यम् इति कथयन्ति व्याकरणशास्त्रे। वाप्याम् अश्वः इति यदि वदामः तर्हि लौकिकविग्रहवाक्यं, वापी ङि अश्वास इति यदि भवति तदा तस्य अलौकिकविग्रहवाक्यम् इति नाम। तादृश अलौकिकविग्रहवाक्ये तावत् समासे किं भवति? तत्र सुप्रत्ययस्य लोपः भवति। सुप्रत्ययस्य लोपः भवति। तथा च सुप्रत्ययस्य लोपे तावत् किं भवति? वापी अश्वः इति। तदा अपि यदि अनेन सूत्रेण ह्रस्वसमुच्चितः प्रकृतिभावः स्यात् तर्हि वापि अश्वः इति अनिष्टं सञ्जायेत। तन्माभूत् इति तत्र पदसंज्ञा विद्यते। वापी इत्यत्र कुतः इत्युक्ते अंतर्वर्ती पदसंज्ञा विद्यते, अर्थात् तत्र ङि इति प्रत्ययस्य लोपे अपि प्रत्ययलक्षणमाश्रित्य, प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रत्ययलक्षणमाश्रित्य तत्र वापी इत्यस्य पदसंज्ञा विद्यते। तथा च तत्रापि किं स्यात्? ह्रस्वसमुच्चितः प्रकृतिभावः स्यात्। तन्माभूत् इत्येतदर्थं न समासे इत्युक्तवन्तः। समासे तावत् अयं प्रकृतिभावः न भवति ह्रस्वसमुच्चितः इत्यभिप्रायः। तथा च अत्र वाप्यश्वः इति यण आगत्य वाप्यश्वः इति रूपं सिद्ध्यति। एवं सिति च इति अपरं वार्तिकं। सिति च अर्थात् सकारः इत् यस्य सः सित् इत्यभिप्रायः। सकारः इत् तत्र सित्भूत अर्थात् सकार इद्भूत प्रत्यये परे अपि अयं प्रकृतिभावः न भवति इत्यभिप्रायः। इदानीं तत्र पर्षु नस् इत्यस्ति। नस् इति प्रत्ययः भवति। पार्षु नस् इति
पर्षु नस् इति पर्षु इत्यस्ति खलु पर्षु इत्यत्र किं भवति पर्ष्वा नसु वक्तव्यः इति वार्तिकेन नस् प्रत्ययः भवति नस् प्रत्यये सति पर्षु नस् पर्षु इत्यत्र किं भवति नस् इत्यत्र नकारः लोपः भवति एवं सकारस्य लोपः भवति अ इत्येव तिष्ठति पर्षु अ इति तत्र नित्वात् नित् भवति नकारस्य ट ट ड ड न तथा च तत्र किं भवति अचोङ्निति अथवा अत उपदायाः इति तत्र वृद्धिः भवति उपदायाः तथा च पार्षु आ इत्यस्ति पार्षु आ इत्यवस्थायाम् अपि अत्रापि किं स्यात् पार्षु इत्यत्र विद्यमान ऊकारस्य अनेन सूत्रेण इको सवर्णे इत्यादि सूत्रेण ह्रस्वसमुच्चितः प्रकृतिभावः स्यात् तन्माभूत् इत्येतदर्थं सिति च न समासे समासे न भवति एवं सिति च सित् प्रत्यये परे अपि अर्थात् सकार इद्भूत प्रत्यये परे अपि तत्र किं न भवति ह्रस्वसमुच्चितः प्रकृतिभावः न भवति इत्यभिप्रायः तथा च पार्षु इत्यवस्थायां तत्र ह्रस्वसमुच्चितः प्रकृतिभावः न भवति किन्तु किं भवति यण् आगत्य पार्श्वम् इति रूपं सिद्ध्यति इत्यभिप्रायः एवम् अवगतं खलु अवगतम् अद्य एतावदलम् इति मन्ये एतावदलं श्वः पुनः कुर्मः हरे नमः पुनर्मिलामः।